अथ 95तमः सर्गः। आर्तानाम् राक्षसीनाम् तु लङ्कायाम् वै कुले कुले रावणः करुणम् शब्दम् शुश्राव परिदेवितम्। स तु दीर्घम् विनिश्वस्य मुहूर्तम् ध्यानमास्थितः। बभूव परमक्रुद्धो रावणो भीमदर्शनः। सन्दश्य दशनैरोष्ठम् क्रोधसंरक्तलोचनः। राक्षसैरपि दुर्दर्शः कालाग्निरिव मूर्तिमान्। उवाच च समीपस्थान् राक्षसान् राक्षसेश्वरः। क्रोधाव्यक्तकथस्तत्र निर्दहन्निव चक्षुषा। महोदरम् महापार्श्वम् विरूपाक्षम् च राक्षसम्। शीघ्रम् वदत सैन्यानि निर्यातेति ममाज्ञया। तस्य तद्वचनम् श्रुत्वा राक्षसास्ते भयार्दिताः। चोदयामासुरव्यग्रान् राक्षसांस्तान् नृपाज्ञया। ते तु सर्वे तथेत्युक्त्वा राक्षसा भीमदर्शनाः। कृतस्वस्त्ययनाः सर्वे ते रणाभिमुखाययुः। प्रतिपूज्य यथा न्यायम् रावणम् ते महारथाः। तस्थुः प्राञ्जलयः सर्वे भर्तुर्विजयकाङ्क्षिणः। ततो वाच प्रहस्यैतान् रावणः क्रोधमूर्च्छितः। महोदर महापार्श्वौ विरूपाक्षम् च राक्षसम्। अद्य बाणैर्धनुर्मुक्तैर्युगान्तादित्यसन्निभैः राघवम् लक्ष्मणम् चैव नेष्यामि यमसादनम्। खरस्य कुम्भकर्णस्य प्रहस्तेन्द्रजितोस्तथा। करिष्यामि प्रतीकारमद्य शत्रुवधादहम्। नैवान्तरिक्षम् न दिशो न च द्यौर्नापि सागराः। प्रकाशत्वम् गमिष्यन्ति मद्बालजलदावृताः। अद्य वानरमुख्यानाम् तानि यूथानि भागशः। धनुषा शरजालेन वधिष्यामि पतत्रिणा। अद्य वानरसैन्यानि रथेन पवनौजसा। धनुः समुद्रादुद्भूतैर्मथिष्यामि शरोर्मिभिः। व्याकोशपद्मवक्त्राणि पद्मकेसरवर्चसा। अद्य यूथतटाकानि गजवत्प्रमथाम्यहम्। सशरैरद्य वदनैः सङ्ख्ये वानरयूथपाः। मण्डयिष्यन्ति वसुधाम् सनालैरिव पङ्कजैः। अद्य यूथप्रचण्डानाम् हरीणाम् द्रुमयोधिनाम्। मुक्तेनैकेषु नायुद्धे भेत्स्यामि च शतम् शतम्। हतो भ्राता च येषाम् वै येषाम् च तनयो हतः। वधेनाद्य रिपोस्तेषाम् करोम्यश्रुप्रमार्जनम्। अद्य मद्बाणनिर्भिन्नैः प्रस्तीर्णैर्गतचेतनैः। करोमि वानरैर्युद्धे यत्रावेक्ष्यतलाम् महीम्। अद्य काकाश्च गृध्राश्च ये च मांसाशिनोपरे। सर्वांस्तांस्तर्पयिष्यामि शत्रुमांसैः शराहतैः। कल्प्यताम् मे रथः शीघ्रम् क्षिप्रमाणीयताम् धनुः। अनुप्रयान्तु माम् युद्धे येऽत्र शिष्टा निशाचराः। तस्य तद्वचनम् श्रुत्वा महापार्श्वो ब्रवीद्वचः। बलाध्यक्षान् स्थितांस्तत्र बलम् सन्त्वर्यतामिति। बलाध्यक्षास्तु संयुक्ता राक्षसांस्तान् गृहे गृहे। चोदयन्तः पर्ययुर्लङ्काम् लघुपराक्रमाः। ततो मुहूर्तान्निष्पेतु राक्षसा भीमदर्शनाः। नदन्तो भीमवदना नानाप्रहरणैर्भुजैः। असिभिः पट्टिशैः शूलैर्गदाभिर्मुसलैर्हलैः। शक्तिभिस्तीक्ष्णधाराभिर्महद्भिः कूटमुद्गरैः। यष्टिभिर्विविधैश्चक्रैर्निशितैश्च परश्वधैः। भिन्दिपालैः शतघ्नीभिरन्यैश्चापि वरायुधैः। अथानयन् बलाध्यक्षाश्चत्वारो रावणाज्ञया। रथानाम् नियुतम् साग्रम् नागानाम् नियुतत्रयम्। अश्वानाम् 60 खरोष्ट्राणाम् तथैव च। पदातयस्त्वसङ्ख्याता जग्मुस्ते राजशासनात्। बलाध्यक्षाश्च संस्थाप्य राज्ञः सेनाम् पुरस्थिताम्। एतस्मिन्नन्तरे सूतस्थापयामास तम् रथम्। दिव्यास्त्रवरसम्पन्नम् नानालङ्कारभूषितम्।
नानायुधसमाकीर्णम् किङ्किणीजालसंयुतम् नानारत्नपरिक्षिप्तम् रत्नस्तम्भैर्विराजितम् जाम्बूनदमयैश्चैव सहस्रकलशैर्वृतम् तम् दृष्ट्वा राक्षसाः सर्वे विस्मयम् परमम् गताः तम् दृष्ट्वा सहसोत्थाय रावणो राक्षसेश्वरः कोटिसूर्यप्रतीकाशम् ज्वलन्तमिव पावकम् द्रुतम् सूतसमायुक्तम् युक्ताष्टतुरगम् रथम् आरुरोह तदा भीमम् दीप्यमानम् स्वतेजसा ततः प्रयातः सहसा राक्षसैर्बहुभिर्वृतः रावणः सत्त्वगाम्भीर्याद्दारयन्निव मेदिनीम् ततश्चासीन्महानादस्तूर्याणाम् च ततस्ततः मृदङ्गैः पटहैः शङ्खैः कलहैः सह रक्षसा आगतो रक्षसाम् राजा छत्रचामरसंयुतः सीतापहारी दुर्वृत्तो ब्रह्मघ्नो देवकण्टकः योद्धुम् रघुवरेणेति शुश्रुवे कलहध्वनिः तेन नादेन महता पृथिवी समकम्पत तम् शब्दम् सहसा श्रुत्वा वानरादुद्रुवुर्भयात् रावणस्तु महाबाहुः सचिवैः परिवारितः आजगाम महातेजा जयाय विजयम् प्रति रावणेनाभ्यनुज्ञातौ महापार्श्वमहोदरौ विरूपाक्षश्च दुर्धर्षो रथानारुरुहुस्तदा ते तु हृष्टाभिनर्दन्तो भिन्दन्त इव मेदिनीम् नादम् घोरम् विमुञ्चन्तो निर्ययुर्जयकाङ्क्षिणः ततो युद्धाय तेजस्वी रक्षो गणबलैर्वृतः निर्ययावुद्यतधनुः कालान्तकयमोपमः ततः प्रजविताश्वेन रथेन समहारथः द्वारेण निर्ययौ तेन यत्र तौ रामलक्ष्मणौ ततो नष्टप्रभः सूर्यो दिशश्च तिमिरावृताः द्विजाश्च नेदुर्घोराश्च सञ्चचाल च मेदिनी ववर्षरुधिरम् देवश्च स्खलुश्चतुरङ्गमाः ध्वजाग्रेण्यपतद्गृध्रो विनेदुश्चाशिवम् शिवाः नयनम् चास्फुरद्वामम् वामो बाहुरकम्पत विवर्णवदनश्चासीत् किञ्चिदभ्रश्यतः स्वनः ततो निष्पततो युद्धे दशग्रीवस्य रक्षसः रणे निधनशंसीनिरूपाण्येतानि जज्ञिरे अन्तरिक्षात्पपातोल्का निर्घातसमनिस्वना विनेदुरशिवा गृध्रा वायसैरभिमिश्रिताः एतान चिन्तयन् घोरानुत्पातान् समवस्थितान् निर्ययौ रावणो मोहाद्वधार्थम् कालचोदितः तेषाम् तु रथघोषेण राक्षसानाम् महात्मनाम् वानराणामपि चमूर्युद्धायैवाभ्यवर्तत तेषाम् तु तुमुलम् युद्धम् बभूव कपिरक्षसाम् अन्योन्यमाह्वयानानाम् क्रुद्धानाम् जयमिच्छताम् ततः क्रुद्धो दशग्रीवः शरैः काञ्चनभूषणैः वानराणामनीकेषु चकारकदनम् महत् निकृत्तशिरसः केचिद्रावणेन बलीमुखाः केचिद्विच्छिन्नहृदयाः केचिच्छ्रोत्रविवर्जिताः निरुच्छ्वासाहताः केचित् पार्श्वेषु दारिताः केचिद्विभिन्नशिरसः केचिच्चक्षुर्विनाकृताः दशाननः क्रोधविवृत्तनेत्रो यतोऽभ्येति रथेन सङ्ख्ये ततस्ततस्तस्य शरप्रवेगम् सोढुम् न शेकुर्हरियूथपास्ते इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 95तमः सर्गः।